परिपूर्णं तदस्तमे अपराध सहस्राणि क्रियन्ते हरनिशम्मया दासो हिमिदमामत्वा क्षम्यतां जननायक आवाहनं न जानामि न जानामि विसर्जनं पूजाविधिं न जानामि क्षम्यतां गणनायक संपूजकानां परिपालकानां मितेन्द्रियाणां च तपोधनानां देशस्य राष्ट्रस्य कुलस्य राज्ञः करोतु शान्तिं भगवान् गणेशः महागणपतये नमः जपं निवेद्यं मंगलं गणनाथाय महनीय गुणात्मने चक्रवर्ती तनुजाय सार्वभौमाय मंगलं मंगल गणपतये नमः लोकक्षेमार्थे दिव्य मंगल ज्योतिः।